ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच ततश्चानुदिनं धर्मः सत्यं शौचं क्षमा दया कालेन बलिना राजन् क्षत्रियायुर्बलं स्मृतिः वित्तमेव कलौ नृणां जन्माचारगुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि दाम्पत्ये बेरुचिर्हेतुर्मायैव व्यावहारिके स्त्रीत्वे पुंस्त्वे च हि रतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमख्याता वन्योन्यापत्तिकारणम् आवृत्या न्यायदौर्बल्यं पाण्डित्ये चापलं वचः अनाढ्यतैव साधुत्वे साधुत्वे दम्भ एव तु स्वीकार एव चोद्वाहे स्नानमेव प्रसाधनम् दूरे वार्यायनं तीर्थं लावण्यं केशधारणम् उदरं भरता स्वार्था सत्त्वे धाष्ट्यमेव हि दाक्ष्यं कुटुम्बभरणं यशोर्थे धर्मसेवनम् एवं प्रजाभिरदुष्टाभिराकीर्णे क्षितिमण्डले ब्रह्मवर्णक्षत्रशूद्राणां युबली भविता नृपः प्रजा हि लुब्धैराजन्ये निग्रणैर्दस्युधर्मभिः आच्छिन्नदारद्रविणा यास्यन्ति गिरिकानना शाकमूलामिषक्षौद्रा फलपुष्पाष्टिभोजना अनावृष्टा विनङ्क्षन्ति दुर्भिक्षाकरपीडिता शीतवाता तपप्रावृढहिमैरन्योन्यतः प्रजा क्षुत्रिडव्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया त्रिंशद्विंशतिवर्षाणि परमायुः कलौ नृणाम् क्षीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदपथे नृणाम् पाखण्डप्रचुरे धर्मे दस्युप्रायेषु राजसु चौर्यानृतवृथा हिंसा नानावृत्तिषु वै नृषु
शूद्रप्रायेषु वर्णेषु छागप्रायासु धेनुषु गृहप्रायेषु आश्रमेषु यौनप्रायेषु बन्धुषु अणुप्रायासु सतीषु समिप्रायेषु स्नानुषु विद्युतप्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलौ गतप्राये जनेतु खरधर्मिणी धर्मत्राणाय सत्त्वेन भगवानवतरिष्यति चराचर गुरोर्विष्णोरीश्वरस्याखिलात्मनः धर्मत्राणाय साधूनां जन्मकर्मापनुत्तये शम्भलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशसा कलके प्रादुर्भविष्यति अश्वमासो गमारुह्य देवदत्तं जगत्पतिः असिना साधुदमनामस्तैश्वर्या गुणान्वितः विचरन्नासु नाचोण्यां हयेन प्रतिमद्युभिः द्युतिः नृपलिङ्गच्छदोदस्योन्कोटिशो निहनिष्यति अथ तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेवाङ्गरागादे पुण्यगन्धानिलस्पृशा पौरजानपदानां वै हते स्वखिलदस्युषु तेषां प्रजा विसर्गश्च स्थविष्ठासां भविष्यति वासुदेवे भगवते सत्त्वमूर्तौ हृदि स्थिते यदावतीर्ण भगवान् कल्कि धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजासु तेश्च सात्विकी यदा चन्द्रश्च सूर्यश्च तथा तिस्य बृहस्पतिः एकरासौ समेष्यन्ते तदा भवति तत्कृता तेति तावर्तमाना ये भविष्यन्ति च पार्थिवा तेता उद्देशता प्रोक्ता वंशीया सोमसूर्ययोः आरभ्य भवतो जन्म यावन्नन्दाभिषेचना एतद्वर्षसहस्रं 215 सप्तर्षीणां तु यौ पूर्वौ दृश्येते उदितौ दिवि तयोस्तु मध्ये नक्षत्रं दृश्यते यः समं निशि तेनैता ऋषयो युक्ता तिष्ठन्त्यब्दशतं नृणाम् ये त्वदीये द्विजा काले अधुना चाश्रिता मघा विष्णु
कृष्णो न भगवतो भानो कृष्णाख्योऽसौ दिवङ्गतः तदा विशदकलिर्लोकं पापे यदरमति जनः यावत्सापादपदमाभ्यां स्पृशन्नास्ति रमापतिः तावत् कलिर्वै पृथिवीं पराक्रान्तुं न चाशकत् यदा देवर्षयः सप्तमघासो विचरन्ति तदा प्रवृत्तस्तु कलिर्द्वादशाब्दशतात्मकः यदा मघाभ्यो यास्यन्ति पूर्वाषाढां महर्षयः तदानन्दा प्रवृत्त्येषा कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातस्तस्मिन्नेव तदाहनि प्रतिपन्नं कलियुगमिति प्राहुः पुराविदः दिव्याब्दानां सहस्रान्ते चतुर्थे तु पुनः कृता भविष्यति यदा नृणां मन आत्मप्रकाशका इत्येषमानवो वंशो यथा संख्यायते भुवि तथा विडशूद्रविप्राणां तास्ता गेया युगे युगे एतेषां नामलिङ्गानां पुरुषाणां महात्मनां तथा मात्रावशिष्टानां कीर्तिरेव स्थिता भुवि देवापि सन्तनोर्भ्राता मरुश्चिक्ष्वाकुवंशजः कलापग्राम आसाते महायोगबलान्वितौ ताविहैत्य कलेरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववद् प्रथयिष्यतः कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणेषु वर्तते राजन्नीते मया प्रोक्ता नरदेवा तथा परे भूमौ ममत्वं कृत्वान्ते त्वे मां निधनं गता क्रमबिडभस्म संज्ञान्ते राजनाम्नोऽपि यस्य च भूतदृक्तत्कृते स्वार्थं किं वेद निरयो यतः कथं सेयामखण्डा भूपूर्वै मे पुरुषैर्धृता मतपुत्रस्य च पौत्रस्य मतपूर्वा वंशजस्य वा तेजो वन्नामयं कायं गृहीत्वा आत्मा तया बुधा महीं ममतया चोभौ हित्वान्ते दर्शनं गता ये ये भूपतयो राजन् भुञ्जन्ति भुवमोजसा
काले न ते कृताः सर्वे कथा मात्रा कथा सुचा स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय प्रणताक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की।